प्यारे भक्तों, आज शुक्रवार के दिन हम आपको माता लक्ष्मी का एक ऐसा मंत्र सुनाने वाले हैं जो आपकी गरीबी को आज ही के दिन समाप्त कर देगा। यदि आप माता लक्ष्मी पर विश्वास रखते हैं तो आपके जीवन में पैसों की कमी कभी नहीं आएगी। यह मंत्र आपकी वह सभी ज़रूरतें पूरी करेगा जो एक इंसान अपने जीवन में चाहता है। यदि आज आप यह वीडियो देख रहे हैं तो आप बेहद भाग्यशाली हैं, क्योंकि लक्ष्मी माता ने स्वयं आज आपको चुना है उस धन के लिए जो आप अपने जीवन में पाना चाहते हैं। यदि आप इस मंत्र का 108 बार प्रतिदिन जाप करें तो आपको माता लक्ष्मी का आशीर्वाद शीघ्र ही प्राप्त होगा। धन की देवी लक्ष्मी जी आपके सभी कर्ज को दूर कर देंगी। नौकरी व्यापार में आपकी वृद्धि होगी। कोई नया कार्य शुरू करने वाले हैं तो उसमें आपको सफलता अवश्य मिलेगी। आपके घर में कभी पैसों की कोई दिक्कत नहीं आएगी, किंतु इस बात का ध्यान अवश्य रखना, यदि किसी कारण से इस मंत्र का जाप करने में असमर्थ हैं तो केवल इस मंत्र को अपने मोबाइल में लगाकर 108 बार प्रतिदिन आपको सुनना है। ऐसा करने से भी आपको वही लाभ मिलेगा जो मंत्र को जाप करने से मिलता है। तो चलिए इस मंत्र की शुरुआत करते हैं। ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशये प्रचुरधन देहि देहि क्लीं ह्रीं श्रीं ओम श्रीं ह्रीं क्लीं
त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ
श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ
श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ
श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन्महालक्ष्म्यै अस्माकं दारिद्र्यनाशये प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं